प्रचोदयात् वक्रतुण्डाय विद्महे एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुख प्रचोदयात् दिगंबराय विद्महे अवधूताय धीमहि तन्नो समस्तसद्गुरु साईनाथ प्रचोदयात् दिगंबराय विद्महे पांचजन्याय धीमहि तन्नो भूतनाथ प्रचोदयात् श्री धर्मशास्त्राख्य परिनिवास हरिहरपुत्रायप्प स्वामी देवताभ्यो नमः दिव्यचरणारविन्द्योः वेदोक्त सुवर्ण दिव्यमन्त्र पुष्पाक्षतान् समर्पयामि आत्मनमस्कारान् समर्पयामि यानि कानि च पापानि जन्मान्तर्भूतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवात् राहमां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो रक्ष रक्षो धर्मशास्त्राय परिनिवास हरिहरपुत्रायप्प देवताभ्यो नमः आत्मनमस्कारान् समर्पयामि पुनः पूजां करिष्ये छत्रमार्थापयामि श्यामरम्येश्यामि नित्यं दर्शयामि गीतं श्रावयामि दर्पणं दर्शयामि अश्वानारोहयामि गजानारोहयामि राधानारोहयामि आन्दोलिकाय समस्तभक्तोपचार देवोपचार राजोपचार मंत्रोपचार शक्तोपचार पूजां समर्पयामि అందరూ కూడా ఎవరి గోత్రం వారి పేరు అందరూ కూడా ఒకసారి చెప్పండి क्षेम स्थैर्य धैर्य विजयाभयाय आरोग्य ऐश्वर्याभिवृद्ध्यर्थं श्री धर्मशास्त्र परिनिवास हरिहरपुत्रायप्प स्वामी देवता परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थं यत्पूजितं मया देवा परिपूर्णं तदस्तु ध्यान आवाहनादि षोडशोपचार पूजा भगवान् अष्ट